Namaste. Welcome to part 2 of the Ajanta Napumsakalinga Prakaranam series. Today we will be learning the Ikarantaha Napumsakalinga Shabdaha. This is a review of each case along with their English meanings. Ikarantaha Napumsakalingaha Dadhi Shabdaha. Dadhi, Dadhini, Dadhini. Dadhi, Dadhini, Dadhini. Dadhna, Dadibhyam, Dadhibihi. Dadhne, Dadibhyam, Dadibhyaha. Dadhnaha, Dadibhyam, Dadibhyaha. Dadnaha, Dadnoho, Dadnam. Dadni, Dadhani, Dadnoho, Dadishu. He Dadni, हे धदनी, हे धद्नोहो, हे धदिषु. इकारान्तः नपुंसकलिङ्गः अस्ति शब्दः. अस्ति, अस्थिनि, अस्थीनि. अस्ति, अस्थिनि, अस्थीनि. अस्त्ना, अस्तिभ्याम्, अस्तिभिः. अस्त्ने, अस्तिभ्याम्, अस्तिभ्यः. अस्त्नः, अस्तिभ्याम्, अस्तिभ्यः. अस्त्नः, अस्त्नोः, अस्त्नाम्. अस्त्नि, अस्त्नि, अस्त्नोः, अस्थिषु. हे अस्थे, हे अस्थि, हे हस्थिनि, हे अस्तीनि. इकारान्तः नपुंसकलिङ्गः सक्थि शब्दः. सक्थि, सक्थिनि, सक्थीनि. सक्थि, सक्थिनि, सक्थीनि. सक्थ्ना, सक्थिभ्यां, सक्थिभिः. सक्थ्ने, सक्थिभ्यां, सक्थिभ्यः. सक्थ्नः, सक्थिभ्यां, सक्थिभ्यः. सक्थ्नः, सक्थ्नोः, सक्थ्नां. सक्थ्नि, सक्थनि, सक्थ्नोः, सक्तिषु. हे सक्थे, हे सक्थि, हे सक्थिनि, हे सक्थीनि. इकारान्तः नपुंसकलिङ्गः अक्षि शब्दः. अक्षि, अक्षिणि, अक्षीणि. अक्षि, अक्षिणि, अक्षीणि. अक्ष्णा, अक्षिभ्याम्, अक्षिभिः. अक्ष्णे, अक्षिभ्याम्, अक्षिभ्यः. अक्ष्णः, अक्षिभ्याम्, अक्षिभ्यः. अक्ष्णः, अक्ष्णोः, अक्ष्णाम्. अक्ष्णि, अक्षनि, अक्ष्णोः, अक्षिषु. हे अक्षे, हे अक्षि, हे अक्षिणि, हे अक्षीणि. These are the words which we have learned today. Dadhi means curd. Asthi means bone. Sakthi means thigh. Akshi means eye. Dhanyavadaha.